संदर्भमधिकृत्य मया श्लोकद्वयं लिखितं। श्लोकद्वयं सर्वान् भावान् श्रावयामि। अत्र मञ्चे समुपस्थिताः ये विद्वांसः तान् प्रणम्य अन्ये ये समुपस्थिताः अत्र सम्मेलने समागतान् अभिनन्द्य श्लोकद्वयं मया विलिखितं श्रावयितुमिच्छामि। वेङ्कटरमण महोदयेन तावत् गङ्गाधारावत् यो वा विषयः अस्मिन् संस्कृतविषये संस्कृत अभिवृद्ध्यै श्रावितः सः सर्वदा श्लाघनीयः। सर्वदा श्लाघनीयः। ते तावत् संस्कृतज्ञाः सम्यक् सन्ति। अतीव रोचकतया उपन्यासं दत्तवन्तः। प्रतिगृहं संस्कृतमयं भवतु इति तेषां मनीषा वर्तते। तादृशी मनीषा या वर्तते सा सार्थकरूपेण भवितव्या। संस्कृतविषये मया श्लोकद्वयं तत्र विलिखितमासीत्। तत् पठित्वा सर्वान् अत्र श्रावयितुम् इच्छामि। श्रौतस्मार्तपथानुगो विजयते काप्रे नरेन्द्राह्वयः। श्रौतस्मार्तपथानुगो विजयते काप्रे नरेन्द्राह्वयः। यस्याख्यक्षपदे भविष्यति मुदा प्रान्तीय सम्मेलनम्। श्रुत्वान्तःकरणं मदीयमभवत् मोदप्रमोदान्वितं। श्रीमत्संस्कृतभारती प्रदिशता सन्मङ्गलान् सर्वदा। या संस्कृतभारती वर्तते सा सर्वान् अस्मान् तावत् विश्वस्य सन्मङ्गलान् सर्वदा प्रदिशता प्रददातु इति कामये। अस्मिन् संस्कृतभारत्याः तावत् अध्यक्षपदे ये नियुक्ताः सन्ति नरेन्द्राह्वयाः काप्रे महाभागाः श्री श्रौतस्मार्तपथानुगाः सन्ति। ते तावत् अस्मिन् अस्य प्रान्तीय सम्मेलनस्य अध्यक्षपदे नियुक्ताः। तेषाम् अध्यक्षपदे इयं सभा सम्यक् सुधर्मेव देवसभेव तावत् अत्र सभा समायोजिता वर्तते। अस्यां सभायां तावत् सुरसदृशाः देवसदृशाः सर्वे विद्वांसः समुपस्थिताः। संस्कृतसेवनाय समर्पितजीवनाः बहवः अत्र सन्ति। ते तावत् पूर्णतया पूर्णकालिकाः अपि केचन वर्तन्ते। ते तावत् सर्वदा अभिनन्दनीयाः। पूर्णकालिकत्वेन यैः तावत् समयः संस्कृतभारत्यै समर्पितः ते तावत् सर्वदा अभिनन्दनीयाः। तस्मात् कारणात् तान् अहं तावत् अभिनन्दामि। विज्ञानैकविभूषितो विजयते लक्ष्मीनाथ महोदयः। प्रविलसज्ञानैकभूषावृतः लक्ष्मीनाथ महोदयो। प्रविलसज्ञानैकभूषावृतः सत्यश्री समुपासनैककुशलो वेदैकमार्गामुगः। श्रीमत्संस्कृतभारती सुरसरित्संवेदने तत्परः। श्रीमत्संस्कृतभारती सुरसरित्संसेवने तत्परः। सर्वान् पूर्णमनोरथान् प्रकुरुता भाषासु संसेविता। सर्वान् पूर्णमनोरथान् प्रकुरुता भाषासु संसेविता। अस्य उपाध्यक्षपदे तावत् ते तावत् नियुक्ताः सन्ति लक्ष्मीनाथ महोदयाः। अस्मदीयाः वयं तावत् को इंटरव्यू मध्ये तावत् अस्माकं मम तावत् प्रथमतः पदवी प्रदत्ता आसीत्। तदनन्तरं ये तावत् तत्र गताः सन्ति। अहं तावत् काशीवासी अहम् अभवम्। अस्मत् पितृजनानां कृपया तावत् काश्यां वासः। ఆయన నేను అబ్బో తాండూరుకి రానన్నాడు. ఎందుకు వాడు పోవాలంటే కాశీకి వెళ్ళిపోయాడు. సత్రం పెట్టుకుని వాడు బాగా भगवान् नाम उल्लेखः प्रकृतः। एते तावत् अस्मदीयाः सहाध्यायिनः अस्मदीयाः सन्ति। लक्ष्मीनाथमहोदयः तिरुमलि लक्ष्मीनाथाचार्याः एते सन्ति। ते तावत् अस्मिन् तावत् संस्कृतभारत्याः उपाध्यक्षपदे विराजन्ते। तस्मात् कारणादेव इयं सभा तावत् अतीव विराजत। यथा चित्राचन्द्रमसो इव चित्रया युक्तः चन्द्रमा यथा विराजते तथा इयं सभा तावत् इदानीं विराजते।
अस्यां सभायां नैके सम्मुखिताः सन्ति विद्वांसः ते तावत् सर्वदा कार्यकर्तारः बहवः अत्र आगताः सर्वेषां तावत् अभिनन्दनपूर्वकं संस्कृतभारती तावत् सर्वत्र प्रचाराय सर्वे तावत् अग्रे आगत्य संस्कृतभारतीं तावत् स्वकीयां भाषां मत्वा गृहे गृहे तावत् तस्य प्रचारं कुर्वन्तु प्रसारं कुर्वन्तु तस्य तावत् समृद्धिजीवनाः भवन्तु ते तावत् सर्वे धन्याः एव तान् धन्यान् अहं तावत् पुनः पुनः स्मरन् विरमामि इदानीं हर नमः पार्वतीपतये हर महादेव हर वर्धतां संस्कृतभारत जयतु संस्कृतं जयतु भारत कार्य संपन्न